महर्षि पतंजलि प्रणीतं योगदर्शनं प्रथमोऽध्यायः समाधिपादः। अथ योगानुशासनं योगश्चित्तवृत्तिनिरोधः तदा द्रष्टुः स्वरूपे अवस्थानं हृतिशारूप्यमितरत्र वृत्तयः पञ्चतयः क्लिष्टा अक्लिष्टाः प्रमाणविपर्ययविकल्पनिद्रा स्मृतयः प्रत्यक्षानुमानागमः प्रमाणानि विपर्ययो मिथ्याज्ञानं तत्रूपप्रतिष्ठं सप्तज्ञानानुपातिवस्तुशून्यो विकल्पः अभावप्रत्ययालम्बना वृत्तिनिद्रा अनुभूतविषया सम्प्रमोषः स्मृतिः अभ्यासवैराग्यां तन्निरोधः तत्र स्थितौ यत्नोऽभ्यासः स तु दीर्घकालनैरन्तर्यसत्कारसेवितो दृढभूमिः द्रष्टानुश्रविकविषयवितृष्णस्य वशीकारशक्या वैराग्यं ततः परं पुरुषख्यातैर्गुणवेतृष्णस्यम् वितर्कविचारानन्दास्मितारूपानुगमात् सम्प्रज्ञातः विरामप्रत्ययाभियासपूर्वः संस्कारशेषो अन्यः भवप्रत्ययो विदेहप्रकृतिलयानां श्रद्धावीर्यस्मृतिसमाधिप्रज्ञापूर्वक इतरेषां तीव्रसंवेगानाम् आसन्नः मुद्रुमध्यादिमात्रत्वात् ततोऽपि विशेषः ईश्वरप्रणिधानाद्वा क्लेशकर्मविपाकाशय्येन परामृष्टः पुरुषविशेष ईश्वरः तत्र निरतिशयं सर्वज्ञबीजं स पूर्वेषामपि गुरुः कालेनानवच्छेतात् तस्य वाचकः प्रणवः तज्जपस्तदर्थभावनं ततः प्रत्येकचेतन अधिगमो अभ्यन्तरायभावश्च व्याधिस्त्यानसंशय प्रमाद आलस्य अविरति भ्रान्तिदर्शन अल्लब्धभूमिकतवानवस्थिस्त्वानि चित्तविक्षेपास्त्यन्तरायाः दुःखदौर्मनस्य अङ्गमे जयत्व श्वासप्रश्वासविक्षेपशः भुवः ततः प्रतिषेधार्थम एकतत्वाभ्यासः मैत्री करुणा मुदितोपेक्षाणां सुखदुःखपुण्य अपुण्यविषयाणां भावनातश्चित् प्रसादनं प्रच्छदर्नविदारणाभ्यां वा प्राणस्य विषयवती वा प्रवृत्तिरतपन्ना मनसः स्थितिनिबन्धिनी विशोका वा ज्योतिष्मती वितरागविषयं वा चितं स्वप्ननिद्राज्ञानलम्बनं वा यथा विमतध्यानाद्वा परमाणुपरं महत्तत्त्वा सोऽस्य वशीकारः क्षीणवृत्तेर्विजातस्येव मणेन ग्रहितृग्रहणग्राह्येषु ततस्ततदञ्जनता क्षमापतिः तत्र शब्दार्थज्ञानविकल्पैः संकीर्णाशवितर्काशमापतिः स्मृतिपरिशुद्धौ स्वरूपशून्येवार्थमात्रनिभासनिर्वितर्का एतयैव सविचारा निर्विचारा च सूक्ष्मविषया व्याख्याता सूक्ष्मविषयत्वं चालिङ्गपर्यवसानं ता एव सवीजः समाधिः निर्विचारवैशारद्ये अध्यात्मप्रसादः वृतंबरात् तत्र प्रज्ञा श्रुतानुमानप्रज्ञाभ्यामन्यविषया विशेषार्थत्वात् तच्चः संस्कारो अन्यसंस्कारप्रतिबन्धी तस्यापि निरोधे सर्वनिरोधानिर्विजः समाधिः इति पतञ्जलिविरचिते योगसूत्रे प्रथमः समाधिपादः। द्वितीयोऽध्यायः साधनपादः।
तपः स्वाध्यायेश्वर प्रणिधानानि क्रियायोगः समाधिभावनार्थः क्लेशतनुकरणार्थश्च अविद्यास्मिता रागद्वेषाभिनिवेशः क्लेशः अविद्याक्षेत्रमुतरेषां प्रक्षुप्ततनुविच्छिन्नोद्धारणाम् अनित्य अशुचि दुःखानात्मषु नित्यशुचि सुखात्मख्यातेरविद्या दग्दर्शनशक्युरेकात्मते भास्मिता सुखानुसही रागः दुःखानुसही द्वेषः सरसवाहि विदुषो अपि तथारूढोऽभिनिवेशः ते प्रतिप्रसवः हेयः सूक्ष्मः ध्यानहेयस्तद्वृत्तयः क्लेशमूलः कर्माशयो द्रष्टाद्रष्टजन्मवेदनीयः सतीमूले तद्विपाको चात्यायुर्भोगः देहलादपरितापफलः पुण्य अपुण्यः हेतुत्वात् परिणामतापसंस्कारदुःखेर्गुणवृत्तिविरुद्धा च दुःखमेव सर्वविवेकिनः हेयं दुःखम् अनागतं द्रष्टुदृश्ययो संयोगो हेयहेतुः प्रकाशक्रियास्थितिस्थिलं उतेन्द्रियात्मकं भोग अपवर्गात् दश्यं विशेष अविशेषलिङ्गमात्र अलिङ्गानि गुणपर्वाणि द्रष्टादशिमात्रशुद्धोऽपि प्रत्ययानुपश्यः तदर्थ एव दृश्यस्त्यात्मा कृतार्थप्रतिनष्टं प्यनष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्तयोः स्वरूप उपलब्धिहेतुः संयोगः तस्य हेतुरविद्या तदभावात् संयोग अभावहानं तद्दृश्येः कैवल्यं विवेकख्यातेरविप्लवहानोपायः तस्य सप्तधा प्रान्तभूमिः प्रज्ञा योग अंग अनुष्ठानादक्षुद्धिशये ज्ञानदीप्तिरविवेकख्यातेः यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधय अष्टाव अंगानि अहिंसा सत्य अस्तेय ब्रह्मचर्य अपरिग्रह यमाः जातिदेशकालसमयानवच्छिन्नः सार्वभौमा महाव्रतं शौच संतोष तपः स्वाध्यायेश्वर प्रणिधानानि नियमः वितर्कबाधने प्रतिपक्षभावनं वितर्काहिंसादय कृतकरित अनुमोदिता लोगक्रोधमोहपूर्वका मृदुमध्यादिमात्रा दुःख अज्ञान अनन्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठायां तत्सन्निधौ वैरत्यागः सत्यप्रतिष्ठायां क्रियाफलाश्रयत्वम् अस्तेयप्रतिष्ठायां सर्वरत्नोपस्थानं ब्रह्मचर्यप्रतिष्ठायां वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकथन्ता संबोधः शौचात् स्वाङ्गजुगुप्सा परेरसंसर्गः सत्त्वशुद्धिशौमनस्येकाग्रेन्द्रियजयात्मदर्शन योग्यत्वानि च सन्तोषादन उत्तमसुखलाभः कायेन्द्रियशुद्धिरक्षुदिक्षयात् तपस्यः स्वाध्यायात् इष्टदेवता संप्रयोगः समाधिसिद्धिरीश्वरप्रणिधानात् स्थिरसुखम् आसनं प्रयत्नशैथिल्यानन्तसमापतिभ्यां ततोद्वन्द्वान् अभिधातः तस्मिन् सति श्वासप्रश्वासयोगर्तिविच्छेदः प्राणायामः बाह्याभ्यन्तरस्तम्भनवृत्ति देशकालसंख्याभिः परिदृष्टदर्घसूक्ष्मः बाह्याभ्यन्तरविषयाक्षेपि चतुर्धः ततः क्षीयते प्रकाशावरणं धारणासु च योग्यता मनसः स्वविषया संप्रयोगे चित्तस्वरूपानुकारस् इवेन्द्रियाणां प्रत्याहारः ततः परमवश्यतेन्द्रियाणाम् इति पतञ्जलि विरचिते योगसूत्रे द्वितीयः साधनपादः तृतीयोऽध्यायः विभूतिपादः देशबन्धश्चित्तस्य धारणा तत्र प्रत्ययेकतानत्ता ध्यानं
तदेवार्थमात्रनिभारसत्स्वरूपशून्यमेव समाधिः त्रयमेकत्र संयमः तज्जयत् प्रज्ञालोकः तस्य भूमिषु विनियोगः त्रयम् अन्तरङ्गः पूर्वेभ्यः तदपि बहिरङ्गनिर्विजस्य व्युत्थाननिरोधसंस्कारयोरभिभवप्रादुर्भावो निरोधक्षणचितान्वयो निरोधपरिणामः तस्य प्रशान्तवाहिता संस्कारात् सर्वार्थतैकाग्रतयोः क्षयोदयो चितस्य समाधिपरिणामः ततः पुनः शान्तोदितौ तुल्यप्रत्ययो चितस्यैकाग्रतापरिणामः एतेन भूतेन्द्रियेषु धर्मलक्षणावस्थापरिणामा व्याख्यातः शान्तोक्तितापव्यपदेश्य धर्मानुपातिधर्मी क्रमान्यत्वं परिणामान्यत्वे हेतुः परिणामत्रयसंयमाद् अतीत अनागत ज्ञानम् शब्दार्थप्रत्ययानामितरेतराध्यासात् शङ्करस्ततः प्रविभाग संयमात् सर्वभूतभृतज्ञानम् संस्कारसाक्षात्करणात् पूर्वच्छातिज्ञानम् प्रत्ययस्य परचितज्ञानम् न च तत्सालम्बनं तस्या विषयीभूतत्वात् कायरूपसंयमात् तत्ग्राह्यशक्तिस्तम्भे चक्षुः प्रकाशसंप्रयोगे अन्तर्धानम् एतेन शब्दाद्य अन्तर्धानम् उक्तं सोपक्रमं निरूपक्रमं च कर्म तत्संयमात् परात् ज्ञानम् अरिष्टेभ्यो वा मैत्र्यादिषु फलादीनि बलेषु हस्तिफलादीनि प्रवृन्तया लोकन्यास्यात् सूक्ष्मव्यवहितविप्रकृष्टज्ञानम् भुवनं ज्ञानं सूर्यसंयमात् चन्द्रे तारव्युः ध्रुवे ततप्यतिज्ञानं नाभिचक्रिकायव्युः ज्ञानं कण्ठकुपेक्षुतपिपाशा निवृत्तिः कूर्मनाडयास्थैर्यं मूर्धज्योतिषसिद्धदर्शनं प्रातिभाद्वा सर्वं हृदयेच्चित्तसंवितं सत्त्वपुरुषयोरन्त्यन्ता संकीर्ण्योः प्रत्यया विशेषो भोगः परार्थत्वात् स्वार्थसंयमात् पुरुषज्ञानम् ततः प्रातीव श्रावणवेदनादश स्वादवार्ता जायन्ते ते समादावोपसर्गा व्युत्थाने सद्यः बन्धकारणशैथिल्यात् प्रचारसंवेदनात् चितस्य परशरीरावेशः उदानजयाज्जलपङ्ककण्ठकादिष्वशङ्ग उत्क्रान्तिश्च समानजयाज्जलवलनं श्रोताकाशयोः सम्बन्धसंयमादिभ्यं श्रोतं कायाकाशयोः सम्बन्धसंयमाललकुतुल समापतेष्वाकाशगमनं बहिर्कल्पिता वृत्तिर्महाविदेह ततः प्रकाशावरणक्षयः स्थूलस्वरूपसूक्ष्मान्वह्याथर्वत्वसंयमादभूतजयः ततो अणिमादिप्रादुर्भावः कायसम्पदधर्मानपितातश्च रूपलावण्यबलव्रज संहनत्वानि कायसम्पत् ग्रहणस्वरूपाश्मितान्वह्याथर्वत्वसंयमाद इन्द्रियजयः ततो मनोज्वितं विकरणभावः प्रधानजयश्च सत्त्वपुरुषायन्त्याख्यातिमात्रस्य सर्वभावाधिष्ठातृत्वं सर्वज्ञातृत्वं च तद्वैराग्यादपि दोषबीजक्षये कैवल्यं स्थान्युपनिमन्त्रणे सङ्गस्मयाकरणं पुनर्निष्ठप्रसङ्गत क्षणतत्क्रमयोः संयमादविवेकजं ज्ञानं जातिलक्षणदैशैरन्यतानवच्छेदात् तुल्ययोस्ततः प्रतिः तारकं सर्वविषयं सर्वथा विषयक्रमञ्चेति विवेकजं ज्ञानं सत्त्वपुरुषयोः शुद्धिशाम्ये कैवल्यम् इति पतञ्जलिविरचिते योगसूत्रे तृतीयो विभूतिपादः चतुर्थोऽध्यायः कैवल्यपादः
जन्मौषधिमन्त्रतपः समादिज्यः सिद्धयः चात्यन्तरपरिणामः प्रकृत्तया पुरात् निमित्तं प्रयोजकं प्रकृतीनां वरदभेदस्तु ततः क्षत्रकवत् निर्माणचितान्यश्मितमात्रात् प्रवृत्तिभेदे प्रयोजकं चितम् एकम् अनेकेषां तत्र ध्यानजम् अनाशयं कर्म अशुक्ल अकृष्णं योगिनस्त्रिविधभितरेषां ततस्तद्विपाकानुगुणानामेव अभिव्यक्तरवासनानां जातिदेशकालविवहितानां प्यानन्तर्य स्मृतिसंस्कारयोर एकरूपत्वात् तासामनादित्वं च शिष्यो नित्यत्वात् हेतुफलाश्रयालम्बनैः संगृहीतत्वादेशामभावेत्तद्भावः अतीत अनागतं स्वरूपतो अस्त्यद्वभ्यतात्तर्माणां ते व्यक्तसूक्ष्मा गुणात्मानः परिणामैकत्वात् वस्तुतत्त्वं वस्तुसाम्येचीतभेदातयोर्विभक्तः पन्थः न चैक्षिततन्त्रं वस्तु तत्प्रमाणकं तदा किमस्यात् तदुपरागापेक्षितवाचचितस्य वस्तु ज्ञातज्ञातं सदा ज्ञाताश्चितवृत्तयस्तत्प्रभोः पुरुषस्य परिणामित्वात् न ततश्वाभासं दृश्यत्वात् एकसमये चोभयानवद्धारणं चितान्तरदृश्ये बुद्धिबुद्धेरप्रतिसंग स्मृतिशङ्करश्च चितेरप्रतिसंक्रयामायास्तदाकारापतस्वबुद्धिसंवेदनं द्रष्टुदृश्योपरक्तं चितं सर्वार्थं तदसंख्येयवासनाभिश्रितमपि परार्थसंहत्यकारित्वात् विशेषदर्शीन आत्मभावभावना विनिवृत्तिः तदा विवेकनिम्नं कैवल्यप्रागपारं चितं तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः आनमेषां क्लेशवदुक्तं प्रसंख्यान्यप्यकुशितस्य सर्वथा विवेकख्यातधर्ममेघः समाधिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलाप्यतस्य ज्ञानस्यानन्त्याजज्ञेयम् अल्पं ततः कृतार्थनां परिणामक्रमसमाप्तेर्गुणानां क्षणप्रतियोगी परिणामपरान्तनिग्राह्यः क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिरिति पतञ्जलिविरचिते योगसूत्रे चतुर्थः कैवल्यपादः इति श्रीपातञ्जलयोगसूत्राणि।